ॐ श्रीमात्रे नमः। Sri Lalita Sahasranama is in the 36th chapter of Lalitopakhyana in Brahmanda Purana. Lalita Sahasranama is held as a sacred text for the worship of the goddess Lalita Devi, the Divine Mother in the form of Shakti. This shloka is presented in the form of instructions imparted to the sage Agastya by Hayagriva, who is an incarnation of Sri Mahavishnu. The temple at Thirumeeyachur near Kumbakonam is said to be the place where sage Agastya was initiated into this Sahasranama. Lalita Sahasranama was composed by 8 Vagdevis upon the command of Devi Sri Lalita herself. The Lalita Sahasranama tells us the truth that one can worship Lalita Devi only if she wishes us to do so. This shloka is organized based on the 5 functions, Panchakrityam. They are Srishti, creation, Sthiti, protection, Samharam, destruction, Tirodhanam, veiling of individual consciousness through Maya, and Anugraham, unveiling, making the individual realize the truth beyond Maya. The mother presides over these 5 functions and hence is called Panchakritya Parayana. The representatives of these 5 functions, Brahma, Vishnu, Rudra, Ishvara and Sadashiva, derive their life force from the mother. This means Devi is the aspect of Brahma during creation, aspect of Vishnu during sustenance, and aspect of Rudra during dissolution. Now let's begin the chant. Asya Shri Lalita Sahasranama Stotramala Mantrasya Vashinyadivagdevata Rishayah Anushtup Chandah Shri Lalita Parameshwari Devata Shrimadvagbhavakuteti Bijam Madhyakuteti Shaktihi Shaktikuteti Kilakam Shri Lalita Mahatripura Sundari Prasada Siddhidwara Chintita Phala Vaptyarte Jape Viniyogah. Dhyanam Sinduraruna Vigraham Trinayanam Manikyamaulispurat Taranayakashekharam Smitamukhi Mapinavakshoruham Panibhyamalipurnaratnachashakam Raktotpalam Bhibratim Saumyam Ratnagatastharaktacharanam Dhyayet Paramambikam. Om Shri Mata Shri Maharajni Shrimad Simhasaneshwari Chidagnikunda Sambhuta Devakarya Samudhyata Udyadbhanu Sahasrabha Chaturbahu Samanvita Ragaswarupa Pashadhya Krodhakarankushojvala Manorupekshikoddanda Panchatanmatra Sayaka Nijaruna Prabhapura Majjad Brahmanda Mandala Champaka Shoka Punnaga Saugandhi Kalasatkasha Kuruvinda Manishreni Kanat Kotira Mandata Ashtami Chandra Bibhraja Dalikasthala Shobhita Mukachandra Kalankaba Mruganabhi Visheshaka Vandanasmara Mangalya Gruhatorana Chillika Vaktralakshmi Parivaha Chalanina Bhalochana Navachampaka Pushpabha Nasa Danda Virajita Tarakanti Tiraskari Nasa Bharana Bhasura Kadamba Manjari Klapta Karnapura Manohara Tatankayugali Bhuta Tapanodupa Padmaraga Shiladasha Paribhavi Kapolabuhu Navavidruma Bimbashri Nyakkari Radanachada Shuddha Vidyankurakara Dvijapankti Dvayojvala Karpura Vitika Moda Samakarshi Digantara Nija Sallapa Madhurya Vinirbatsifta Kachapi Mandasmita Prabhapura Majjat Kamesha Manasa Anakalita Sadrushya Chubuka Shri Virajata. कामेशबद्धमाङ्गल्या सूत्रशोभितकन्धरा। कनकाङ्गदकेयूरा कमनीयभुजान्विता। रत्नग्रेवेयचिन्ताका लोलमुक्ताफलान्विता। कामेश्वरप्रेमरत्ना मणिप्रतिपणस्तनी। नाभ्यालवालरोमाली लताफलकुचद्वयी। लक्ष्यरोमलताधारा तासमुन्नेयमध्यमा। स्तनभारदलन्मध्या पट्टबन्धवलित्रया। अरुणारुणकौसुम्बा वस्त्रभास्वत्कटीतटी। रत्नकिङ्किणिकारम्या रशनादामभूषिता। कामेशज्ञातसौभाग्या मार्दुमोरुद्वयान्विता। माणिक्यमुकुटाकारा जानुद्वयविराजिता। इन्द्रगोपपरिक्षिप्ता स्मरणतूर्णा भुजङ्गिका। गूढगुल्फा कूर्मपृष्ठा जयिष्णुप्रपदान्विता। नखदीदिति सञ्चन्ना नमज्जनतमोगुणा। पदद्वयप्रभाजाला पराकृतसरोरुहा। शिञ्जानमणिमञ्जीरा मण्डिता श्रीपदाम्बुजा। मराली मन्दगमना महालावण्यशेवधिः। सर्वारुणनवध्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवीसंस्था कदम्बवनवासिनी। सुधासागरमध्यस्था कामाक्षी कामदायिनी। देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्ता शक्तिसेनासमन्विता। सम्पत्करी समारूढा सिन्दूराव्रजसेविता। अश्वारूढादिधिष्ठिताश्वा कोटिकोटिभिरावृता। चक्रराजरथारूढा सर्वायुधपरिष्कृता। गेयचक्ररथारूढा मन्त्रिणी परिसेविता। किरिचक्ररथारूढा दण्डनाथा पुरस्कृता। ज्वालामालिनिकाक्षिप्ता वह्निप्राकारमध्यगा। भण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोपा निरीक्षणसमुत्सुका। भण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता। मन्त्रिणम्भ्या विरचिता विशङ्गावदतोषिता। विशुक्रप्राणहरणा वाराही वीर्यनन्दिता। कामेश्वरमुखालोका कल्पिता श्रीगणेश्वरा। महागणेशनिर्भिन्ना विघ्नयन्त्रप्रहर्षिता। भण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी। कराङ्गुलिनकोत्पन्ना नारायणदशाकृतिः। महापाशुपतस्त्राग्नि निर्दग्धासुरसैनिका। कामेश्वरास्त्रनिर्दग्धा सबण्डासुरशून्यका। ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा। हरनेत्राग्निसन्दग्धा कामसञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैका स्वरूपमुखपङ्कजा। कण्ठादकटिपर्यन्ता मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्ना कट्यधोभागधारिणी। मूलमन्त्रात्मिका मूला कूटत्रयकलेबरा। कुलामृत्यैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचारतत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। आज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी। सहस्राम्बुजारूढा सुधासाराभिवर्षिणी। तडिल्लता समरुचिः शक्रोपरि संस्थिता। महाशक्ति कुण्डलिनी विसतन्तुतनीयसी। भवानी भावनागम्या भवारण्या कुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी। भक्तिप्रिया भक्तिगम्या भक्तिवश्या भयापहा। शाम्भवी शारदाराध्या शर्वाणी शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। निरागा रागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निस्संशया संशयज्ञी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारा शमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वा मङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वा तन्त्ररूपा मनोन्मनी। माहेश्वरी महादेवी महालक्ष्मीर्मुडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महेश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्पा महाताण्डवसाक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानाघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्रज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्तृर्ब्रह्मरूपा गोप्तृगोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभः सहोदरी। उन्मेषनिमिषोत्पन्ना विपन्ना भुवनावली। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरी कृतपादाब्जधूलिका। सकलागमसन्दोहा शुक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिका नादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपा विवर्जिता। ह्रींकारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रनत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्बकुसुमप्रिया। कल्याणी जगती कन्दा करुणारससागरा। कलावती कलालापा कान्ता कादम्बरीप्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपक्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धि विनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्ध्या वन्दारूजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचिनी। संवृता शेषपाषण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्ता संहालादनचन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूता ब्रह्माद्यानन्दसन्ततिः। परा प्रत्यक्षति रूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओढ्यानपीठनिलया बिन्दुमण्डलवासिनी। रहोयागक्रमाराध्या रहस्तर्पणतर्पिता। सद्यप्रसादिनी विश्वा साक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्या परिपूरिता। नित्यक्लीना निरुपमा निर्वाणा सुखदायिनी। नित्या षोडशिखारूपा श्रीकण्ठार्धशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिर्व्यक्ता व्यक्ता व्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेशनयना कमुदालादकौमुदी। भक्तहार्दतमोभेदा भानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्चक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृति सन्ध्या द्विजवृन्दानिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सीममहिमा नित्या यौवना मदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डबुः। चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौला मार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिर्धृतिः। शान्तिस्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रो शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना। कट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायस्नानप्रिया त्वक्स्था पशुलोकभयङ्करी अमृतादि महाशक्ति संवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामभावदनद्वया दंष्ट्रोज्ज्वलाक्षमालाधिधररुधिरसंस्थिता। कालरात्रादिशक्नौघवृत्तौ स्निग्धौ धनप्रिया महावीरेन्द्रवरदा राखिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता वज्रादिकायुधोपेता डामुर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गूढान्नप्रीतमानसा समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वादिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा शूलाध्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यनासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्यैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्ला संस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिर्पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्चिता बन्धा मुञ्चिनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादि जगत्प्रसुः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्निर्यन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिर्परानिष्ठा प्रज्ञानघनरूपिणी माद्विपानालसामत्ता मातृकावर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूता कमला कोटिसेविता शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुप्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहास्वाज्वलन्मुखी गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभुः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ता तिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यलापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्डा जननी दिव्यविग्रहा। क्लींकारी केवला गुह्या कैवल्यपददायिनी त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरा तिलकाञ्चिता उमा शैलेन्द्रतनया गौरीगन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुदार्चिता लीला क्लप्तब्रह्माण्डमण्डला। अदृश्या दृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दयुगन्धरा। इच्छाशक्ति ज्ञानशक्ति क्रियाशक्तिस्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिर्रजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैता द्वैतवर्जिता। अन्नदा वसुदा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दबलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्या दायिनी राज्यवल्लभा राजत्कृपा राजपीठा निवेशिता निजाश्रिता। राज्यलक्ष्मीर्कोशनाथा चतुरङ्गबलेश्वरी साम्राज्यदायिनी सत्या सन्दसागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकालपरिच्छिन्ना सर्वगा सर्वमोहिनी सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रियालयकरी लज्जारम्भादिवन्दता। भवदा वसुधा वृष्टिर्पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्ता चित्तकेकी गणाघना रोगपर्वतदम्बोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना अर्पणा चण्डिका चण्डा मुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वा लोकेशी विश्वधारिणी त्रिवर्गदा त्रिसुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियावृता। दुराराध्या दुरादर्शा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्तराजदुः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्या परायणा कपर्दिनी कलामाला कामदुःकामरूपिणी। कलानिधि काव्यकला रसज्ञा रसशेवधिः पुष्ठा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योति परन्धामा परमाणु परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यवृता सत्यरूपा सर्वन्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाषट्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसुः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगग्नि भवचक्रप्रवर्तिनी। छन्दसारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्धामा वैभवा वर्णरूपिणी। जन्ममृत्युजरातप्ता जनविश्रान्तिदायिनी सर्वोपनिषदुदुष्टा शान्त्यतीता कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गता कनत्कनकताटङ्का लीलाविग्रहधारिणी। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्ता त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सदाश्रुतिः। संसारपङ्कनिर्मग्ना समुद्धरणपण्डिता यज्ञप्रिया यज्ञकीर्तिर्यजमानस्वरूपिणी। धर्मधारा धनाध्यक्षा धनधान्यविवर्धिनी विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विदुर्माभा वैष्णवी विष्णुरूपिणी अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वादिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। सव्यमार्गस्था सर्वापद्विनिवारिणी स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्यार्घसमाराध्या चैतन्यकुसुमप्रिया सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुकाम्बुजा कौलिनी केवलानर्घ्या कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी प्रगल्भा परमोदारा परमोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी पञ्चयज्ञा प्रिया पञ्चा प्रेतमञ्चादिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी। सुवासिन्यर्चनप्रीता शोभना शुद्धमानसा बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा अनगाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्याससातिशयज्ञाता षडध्वातीतरूपिणी अव्याजकरुणामूर्तिरज्ञानाद्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैका रूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैका रूपिणी ललिताम्बिका श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां सहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे। श्रीहयग्रीवागस्त्यसंवादे श्रीललितासहस्रनामस्तोत्रकथनं सम्पूर्णम्।